एवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाख्यं गजवक्त्रं चतुर्दकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यः नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। गं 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 गणाधिपतये नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्या पारिषद्य परशतं विघ्नं निघ्नन्ति सततं विश्वक्षेणं तमाश्रये व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे सुखतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयोर्माणमाशुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोदितः त्वमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यं च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवन्नित्यं सर्वदुःखादिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैर्यच्चेन्नरः सथा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो यपिता यतः सर्वाणि भूतानि भवन्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तदा देवो भगवान् देवकीसुतः अमृतांशोद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामा हृदयं तस्य शान्त्यर्देवि नियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णो दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजं देवकीनन्दनषष्ठेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रीति कीलकं शाङ्गधन्वागदाधर इत्यस्त्रं प्रधाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामा सामगत्सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे श्रीसहस्रनाम स्तोत्रजपे विनियोगः
ध्यानं क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लुप्तासनस्तस्फटिकमणिनिभैमौक्तिकैमण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरिविरचितैमुक्तपीयूषवर्षैः आनन्दीनः पुनीयात्तरिनलिनगदाशङ्कपाणिर्मुकुन्दः भूपादौ यस्य नाभिवेदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोद्वैमुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्तं यस्य विश्वसुरनरखगो भोगि गन्धर्वदैत्वैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बोधश्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतबुद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषसाक्षी क्षेत्रज्ञोऽक्षरे एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहपु श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थानुद्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता दातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुष्टष्टस्तविष्टस्तविरो ध्रुवः अग्राह्यः शाश्वतकृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शकृतज्ञकृतिरात्मवान् सुरेशशरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्याल्य पृथ्वी सर्वदर्शनः अजः सर्वेश्वरसिद्धसिद्धिः सर्वाधिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमना सच्चसम्मात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुविश्वयोनिःशुचिस्रवाः अमृतशाश्वतस्थाणुवरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रंश्चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिर्पुनर्वसुः उपेन्द्रो वामनप्रांशो मोघः शुचिरुज्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशपु श्रीमानमेयात्मा महाद्रिधृत् महीश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिद्दमनोहंसः भुजगोत्तमः हिरण्यनाभस्सुतपा पद्मनाभः प्रजापतिः अमृत्यः सर्वदृक्शिंसा सन्दाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्त्राविश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामा सत्यपराक्रमः निमिषो निमिषस्रग्वीवाचस्पतिरुदारतिः अग्रणी ग्रामणी श्रीमान्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्ष सहस्रपात्
आवर्तनो निवृत्तात्मा संवृत्तः सम्प्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वभुग्विभुः सत्कर्ता सत्कृतिस्साधुजह्नुनारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्चिचिः सिद्धार्थसिद्धिसङ्कल्पः सिद्धिदसिद्धिसाधनः वृषा हि वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपासि पिविष्टप्रकाशनः ओजस्तेजो द्युतिधरा प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रान् भास्करस्त्युतिः अमृतांशोद्भवो भानुशशिबिन्दुसुरेश्वरः औषधं जगति सेतु सच्चधर्मपराक्रमः भूतभव्यभवन्नादपवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगातिकृद्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपस्य सहस्रजित् अनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रदितप्राणप्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्तप्रतिष्ठितः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेव पुरन्दरः अशोकस्तारणस्तारशूरशौरिर्जनेश्वरः अनुकूलस्य तावत्ता पद्मी पद्मनिपेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भशरीरभृत् महद्दिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमसमयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरसहः महीधरो महाभागो वेगवानमितासनः उद्भवक्षोभनो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थानस्थानदो ध्रुवः परद्धि परमस्पष्टतुष्टपुष्टपुज सुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणप्राणधः प्रणवपृथुः हिरण्यगर्भस्य तृज्ञो व्याप्तो वायुरदोक्षजः ऋतुसुदर्शनकालपरमेष्ठी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानुप्रमाणं बीजमव्ययम् अर्धो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूधर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमक्षामः समीहनः यज्ञयुज्ञो महीज्ञश्चाकृतुः सताङ्गतिः सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुहृतसुमुखसूक्ष्मसुगोहसुहृतु मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वच्चीरत्नगर्भोदनेश्वरः धर्मकृद्धर्मी शतशक्षरमक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्तिनेमि स्वस्तस्ता सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमपुरजित्सुरुसत्तमः विनयो जयत्सच्चिसन्दो दाशार्षः स्वान्ततां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महर्षस्वाभाव्योजितामित्रप्रमोदनः आनन्दो नन्दनो नन्दसच्चधर्मा त्रिविक्रमः महर्षि कपिलाचार्यकृतज्ञो मेदिनीपतिः त्रिपदस्त्रिचाश्चा महाशृङ्गकृतान्तकृत् महावराहो गोविन्दशुषेणः कनकाङ्गदिः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनाः भगवान् भगः नन्दीवनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुद्गतिसत्तमः सुधन्वा खण्डपरशुद्धारुणो द्रविणप्रदः दिविसृक्षर्वदृग्वासो वाचस्पतिरयो निजः त्रिसामासामगत्सामनिर्वाणं भेषजं भिषक् सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायणं शुभाङ्गशान्तिदस्रष्टा कुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः
శ్రీవత్సవక్ష శ్రీవాస శ్రీపతి శ్రీమతాం వరః శ్రీధర శ్రీశ శ్రీనివాస శ్రీనిధి శ్రీ విభావన శ్రీధర శ్రీకర శ్రేయ శ్రీమాన్ లోకత్రయాశ్రయ స్వక్షస్వంగ శతానందోర్నందిర్జ్యోతిర్గణేశ్వర విజితాత్మా విధేయాత్మా సత్కీర్తిశ్చిన్న సంశయ ఉదీర్ణ సర్వతశ్చక్షు అనీశ శాశ్వత స్థిర భూషయో భూషణో భూతి విశోక శోకనాశన అర్చిస్మానర్చిత కుంభో విశుద్ధాత్మా విశోధన అనిరుద్ధో ప్రతిరదా ప్రద్యుమ్నోమిత విక్రమ కాలనేమిని వీర శౌరి శూరజనేశ్వర త్రిలోకాత్మా త్రిలోకేశ కేశవ కేశిహ హరి కామదేవ కామపాల కామీకాంతకృతాగమ అనిర్దేశపు విష్ణు వీరోనంత ధనంజయ బ్రహ్మణ్యో బ్రహ్మకృత్ బ్రహ్మ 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 వివర్ధన బ్రహ్మవిద్ బ్రాహ్మణో బ్రహ్మీ బ్రహ్మజ్ఞో బ్రాహ్మణ ప్రియ మహాక్రమో మహాకర్మ మహాతేజ మహోరగ మహాక్రతుర్మహాయజ్ఞ మహాయజ్ఞో మహాహవి స్తవ్యస్తవ ప్రియం స్తోత్రం స్తుత స్తోతారణ ప్రియ పూర్ణపూరయితా పుణ్య పుణ్యకీర్తిరణామయ మనోజవస్తీర్థకరో వసురేతా వసుప్రద వసుప్రదో వాసుదేవో వసుర్వసుమనాహవి సద్గతి సత్కృతి సత్తా సద్భూతి సత్పరాయణ సూరసేనో యదుశ్రేష్ఠ సన్నివాస సుయామున భూతావాసో వాసుదేవ సర్వాసు నిలయో నలః దర్పః దర్పదో దృప్తో దుర్ధరోతా పరాజిత విశ్వమూర్తిర్మహామూర్తిర్దీప్తమూర్తిరమూర్తిమాన్ అనేకమూర్తిరవ్యక్త శతమూర్తిశతాననః ఏకోనైకస్తవ కం కిం యత్తత్పదమనుత్తమం లోకర్బంధుర్లోకనాథో మాధవో భక్తవత్సలః సువర్ణవర్ణో హేమాంగో వరంగశ్చందనాంగది వీరః విషమశూన్యో భృతాశీరచలచలః అమానీమానదో మాన్యో లోకస్వామి త్రిలోకధృత్ సుమేధా మేధజో ధన్య సత్యమేధాధరాధరః తేజో వృషో ద్వితిధర సర్వశస్త్రభృతాం వరః ప్రగ్రహో నిగ్రహో వ్యగ్రో నైకశృంగో గదాగ్రజః చతుర్ముఖిర్చతుర్బాహుశ్చతుర్వ్యూహశ్చతుర్గతిః చతురాత్మా చతుర్భావ చతుర్వేద విదేకపాద్ సమావర్తో నివృత్తాత్మా దుర్జయో దురతిక్రమః దుర్లభో దుర్గమో దుర్గో దురావస దురారిః శుభాంగో లోకసారంగస్తు తంతుస్తంతు వర్ధనః ఇంద్రకర్మ మహాకర్మ కృతకర్మ కృతాగ్రమః ఉద్భవ సుందర సుందోరత్ననాభో సులోచనః అర్కో వాజన శృంగి జయంత సర్వ విజయీ సువర్ణ బిందురక్షోభ్య సర్వవాగీశ్వరేశ్వరః మహాహృదో మహాగర్తో మహాభూతో మహానిధిః కుముదకుందర కుందపర్జన్య పావనో నిలః అమృతం సోమృతపు సర్వజ్ఞ సర్వతోముఖః సులభ సువ్రత సిద్ధ శత్రుజిత్ శత్రుతాపనః న్యగ్రోధో దుంబరో స్వస్థశ్చానూరాంధ్ర నిషూదనః సహస్రార్చి సప్తజిహ్వా సప్తైధ సప్తవాహనః అమూర్తిరన్గోచించో భయకృద్భయనాశనః అనుర్బృహరుత్కృష్య స్థూలో గుణభృన్నిర్గుణో మహాన్ అధృత స్వధృత స్వాంశ ప్రాంగస్వో వంశవర్ధనః భారభృత్కథితో యోగి యోగీశ సర్వకామదః ఆశ్రమశ్రమణ క్షామ సుపన్నో వాయువాహనః ధనుర్ధరో ధనుర్వేదో దండో దమయతాదమః అపరాజిత సర్వసహో నియంతా నియమో యమః సత్యవాన్ సాత్విక సత్య సత్యధర్మపరాయణః అభిప్రాయ ప్రియార్కోర్క ప్రియకృత్ ప్రీతివర్ధనః విహాయ సకతిర్జ్యోతిర్సురజుష్పుః రవిర్విరోచన సూర్యారవిత సవితారవిలోచనః అనంతహృద భుగ్భోక్తా సుఖదోనైకదోగ్రజః అనిర్విన్న సదామర్షి లోకాధిష్టానమద్భుతః సనాతనతమ కపిల కపిరవ్యయః స్వస్తి స్వస్తి కృస్వస్తి స్వస్తి భుక్ స్వస్తి దక్షిణః అరౌద్రకుండలీ చక్రీ విక్రమూర్జిత శాసనః శబ్దాతిక శబ్ద సహశిశిర శర్వరీకరః అక్రూరపేశలో దక్షో దక్షిణ క్షమిణాం వరః విద్యుత్తమో వీతభయ పుణ్యశ్రవణ కీర్తనః ఉత్తారణో దుష్కృతః పుణ్యో దుస్వప్ననాశనః వీరః రక్షణ సంతో జీవనం పర్యవస్థితః అనంతరూపోనంత శ్రీజితమన్యుభ్రయాపహః చతురశ్రో గభీరాత్మా విదిశో వ్యాదిశో దిశః అనాదిర్భూర్భువో లక్ష్మీ సువీరో రుచిరాంగదః జననో జన జన్మాది భీమో భీమ పరాక్రమః ఆధార నిలయో దాతా పుష్పహాస ప్రజాగరః ఊర్ధ్వగ సత్వదాచార ప్రాణద ప్రణవపనః ప్రమాణం ప్రాణనిలయం ప్రాణభృత్ ప్రాణజీవనః
तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञ यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञी यज्ञभुक्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैकानः सामगायनः देवकीनन्दनस्रष्टाक्षितीश पापनाशनः शङ्खभृन्ननन्दकी चक्री शाङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नम इति वनमाली गदी शाङ्गी शङ्की चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदी शाङ्गी शङ्की चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदी शाङ्गी शङ्की चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इतीदं कीर्तने यस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् एदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमुत्रेह च मानवः वेदान्तगो ब्रह्मणे स्यात् क्षत्रियो विजयी भवेत् वैश्योदनसमुद्र स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मार्थार्थी चार्धमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाः भक्तिमान्य सदोत्थाय शुचिसद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयप्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्य रोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नापदः दुर्ज्ञान्यतिरत्यासु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मत्यो वासुदेवपरायण सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेवभक्तानामसुधं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमदीया न श्रद्धा भक्तिसमन्वितः युज्येतात्मशोकक्षान्ति श्रीधृतिश्रुतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे दौश्यचन्द्रार्कनक्षत्रं कं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं शैक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्यं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रं ज्ञेयव च